अंतरिक्षे भवाभि नीलग्रीवास्तिघण्टाः सर्वादाक्षमाचराः नीलग्रीवास्तिघण्टाभिवगुं रुद्रा उपसुताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवाविलोकिताः ये भूतानामधिपतयो विशिखासकवर्धिनः अन्येषु विविध्यं दिवा विपदोदनाने ये पदाम्बुदिरक्षयायलवृतायविदः ऐलवृतायविदः एव एतावन्तस्तभूजागुंसस्तदिशो रुद्राविदस्थिरे तेषागुं सहस्रजोजने वधन्वानि धन्मसीदं भवे नमः त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनो उर्वारुकमिव वन्दना मृत्योर्मुक्षीयमामृताते यो रुद्रो अग्नौ यो अप्सुजवोषधीशयो रुद्रो विश्व भुवना विवेद तस्मै रुद्राय नमो अस्तु तमुष्टु यस्वशस्सु धन्वाजो विश्वस्य क्षयति भेदजस्य यक्ष्मां महेशौ मनसाय रुद्रं नमो ओभिर्देवमसुरन्तु वस्य अजं मे अस्तो भगवान् अजं मे भगवत्तराः अजं मे विश्वभेषजोजगुं शिवाभिमर्षणः एते सहस्रमुखितुम्बासां मृत्योर्मर्त्यायान्तवे तान् यज्ञस्य मायया सर्वान् नवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ओम नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरुद्रो मा विशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि ओम शान्ति शान्ति शान्तिः ओम सहस्रशीर्षं देवं विश्वाक्षं विश्वसम्भुवं विश्वनारायणं देवमक्षरं परमं पदम् विश्वतः परमा नित्यं विश्वनारायणं हरिं विश्वमे वेदं पुरुषस्तद्दिश्यमुपजीवति पतिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्परायणं नारायणपरो ज्योतिरात्मा नारायणपरः नारायणपरं ब्रह्मतत्त्वं नारायणपरः नारायणपरो ध्यानं नारायणपरः यच्चकिञ्चित् जगत् सर्वं दृश्यते श्रूयते पिबा अन्तर्बहिर्जगत् सर्वं अनन्तमव्ययं कविगुं समुद्रेन्दं विश्वसम्भुवं पद्मकोशप्रतीकाशकं दयन्ताप्यदोमुखम् अधो नित्यापितस्यां तेनाभ्यां परितिष्ठति ज्वालमालाकुलं भाति विश्वस्यागतनं महते सन्दलगुं शिलाभिस्कुलं पञ्चाकोटसन्निवान् अस्यान्ते सुतरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितः तस्य मध्ये महानग्निर्विश्वाक्षिर्विश्वतोमुखः सोग्रभोक्तिभजन्धिष्ठन्नाहारमधरकविः तिर्यपूर्धमदसाजीरस्मयस्तस्य सन्ददां सन्तापगतिस्वन्देः तस्य मध्ये वह्निशिखा अनिजोऽर्धा व्यवस्थितः इव रसुलवत्तन्वी पीदाभा